श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं द्वात्रिंशः सर्गः अङ्गदादितः श्रुतलक्ष्मणक्रोधाटोपमतः सुभीतं सुग्रीवं सेवासमय विज्ञो हनुमान् स्वसंकेतित कालातिक क्रम एव रामकोपकारणं प्रतिभात्यतः प्रसाद्य लक्ष्मणं भवेहे प्रयाण सन्नद्धः इति प्रवर्तयति अंगदस्य वच श्रुत्वा सुग्रीव सचिवैः सह लक्ष्मणं कुपितं श्रुत्वा मुमोचासनम् आत्मवान् सचस्तान ब्रवीत् वाक्यं निश्चित्य गुरुलाघवं मन्त्रज्ञान् मन्त्रकुशलो मन्त्रेषु परिनिष्ठितः न मे दुर्व्याहृतं किञ्चित् नापि मे दुरनुष्ठितं लक्ष्मणो राघव भ्राता क्रुद्धः किमिति चिन्तये असुहृद् मामापि मित्रैर् नित्यमन्तरदर्शिभिः मम दोषान् सम्भूताञ्च श्रावितो राघवानुजः अत्र तावत् यथा बुद्धिः सर्वैरेव यथा विधि भावस्य निश्चयस्तावद् विज्ञेयो निपुणं शनैः न क्लवस्ति मम रात्रो लक्ष्मणान्नापि राघवात् मित्रं स्वस्थानकुपितं जनयत्येव सम्भ्रमं सर्वथा सुकरं मित्रं दुष्करं प्रतिपालनम् अनित्यत्वात्तु चित्तानां प्रीतिरल्पेऽपि विद्यते अतो निमित्तं त्रस्तोऽहं रामेण तु महात्मना यन्ममोपहृतं वा शक्यं प्रतिकर्तुं न मन्मया तन्मया सुग्रीवेणैव मुक्ते तु हनुमान् हरिपुङ्गवः उवाच स्वेन तर्केण मध्ये वानरमन्त्रिणां सर्वथा नैतदाश्चर्यं यत्त्वं हरिगणेश्वर न विस्रब्धम् उपकारं कृतं शुभं राघवेण तु वीरेण भयमुत्सृज्य दूरतः त्वत्प्रियार्थं हतो वाली शक्रतुल्यपराक्रमः सर्वथा प्रणयात् क्रुद्धो राघवो नात्र संशयः भ्रातरं संहृतवाल् लक्ष्मणं लक्ष्मीवर्धनम् त्वं प्रमत्तो न जानीषे कालं कालविदाम्बर पुल्लसप्तञ्च दश्मयामो प्रवृत्ता तु शरच्छुभा निर्मलग्रणक्षत्रा द्यौहि प्रणष्टबलाहका प्रसन्नाश्च दिशः सर्वा सरितश्च सरांसि च प्राप्तमुद्योगकालं तु नावैषिक हरिपुङ्गव त्वं प्रमत्त इति व्यक्तं लक्ष्मणोऽयमि हागतः आर्तस्य हृतदारस्य परुषं परुषान्तरात् वचनं मर्षणीयं ते राघवस्य महात्मनः कृतापराधस्य हि ते नान्यत् पश्याम्यहं क्षमम् अन्तरेणाञ्जलिं बद्ध्वा लक्ष्मणस्य प्रसादनात् नियुक्तैर्मन्त्रिभिर्वाच्यो ह्यवश्यं पार्थिवोहितम् इव इत एव भयं त्यक्त्वा ब्रूवीं यावधृतं वचः ब्रवीम्यवधृतं वचः अभिक्रुद्धः समतो हि चापमुद्यम्य राघवः सदेवासुरगन्धर्वं वशे स्थापयितुं जगत् न सक्षमः कोपयितुं यः प्रासाद्य पुनर्भवेत् पूर्वोपकारं स्मरता कृतज्ञेन विशेषतः तस्य मूर्ध्ना प्रणम्य त्वं सपुरः सुहृज्जनः राजांसि तष्ट स्वसमये भर्तुर्भार्येव तद्वशे
रामानुजशासनं त्वया कपीन्द्र युक्तं मनसा अप्यपोहितुं मनोहिते ज्ञास्यति मानुषं बलं स राघवस्यास्य सुरेन्द्रवर्चसः। इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे द्वात्रिंशः सर्गः।